बालमोदिनी कथा। दत्ते वस्तुनि न स्यात् ममता। श्रीकृष्णबोधानन्दः कश्चन प्रसिद्धः सन्यासी। देशविदेशेषु आसन् तस्य शिष्याः। कदाचित् कश्चन आढ्यः भक्तः बहुमूल्यकम् एकं राङ्वम् उपायनीकृतवान्। तत् मन्दहासपूर्वकं स्वीकृतवान् स्वामी। तावता कश्चन विद्वान् तं द्रष्टुम् आगत्य नमस्कृतवान्। स्वामी धनिकेन दत्तं तत् राङ्वं तस्मै विदुषे दत्तवान्। धनिकः तु स्वामिनः पार्श्वे एव आसीत् ननु। आत्मना भक्त्या यत् उपायनीकृतं तत् स्वस्य पुरतः एव अन्यस्मै दत्तं यत् तत् तस्मै न अरोचत। अतः सः स्वामिनं नमस्कृत्य विनयेन उक्तवान्, महात्मन्, मया एतत् राङ्वं भवते उपायनीकृतम्, अतः तत् भवता एव धर्तव्यम् इति। तदा स्वामी विद्वांसम् असूचयत् यत् तत् राङ्वम् अस्मै प्रत्यर्प्यताम् इति। विद्वान् धनिकाय तत् प्रत्यर्पितुम् उद्यतः, किन्तु धनिकः तस्य राङ्वस्य प्रतिस्वीकरणम् अनिच्छन् साधोः एव मुखम् अपश्यत्। तदा स्वामी अवदत्, त्वया राङ्वम् उपायनीकृतम् इति तु सत्यम्, तथापि तस्मिन् तव आसक्तिः न अपगता। इदं न मम इति बुद्ध्या यत् दीयेत तस्य उपयोगः कथं करणीयः इति दात्रा चिन्तनीयं नास्ति, उपदेष्टव्यमपि नास्ति। राङ्वे तव ममत्वबुद्धिः जागर्तिः अद्यापि। तस्मात् एव विदुषे मया यत् दत्तं तत् तव सम्मत्यै न अभवत्। अतः एव मया तत् प्रतिदातुम् उक्तम् इति। एतस्मात् प्राप्तविवेकः सः धनिकः राङ्वस्य प्रतिदानविचारः परित्यक्तव्यः। यथोचितं तस्य वितरणविषये भवतामेव अधिकारः। कृपया राङ्वस्वीकारेण अहम् अनुग्रहणीयः इति विनयेन प्रार्थितवान्। ततः स्वामी धनिकद्वारा एव तत् राङ्वं पण्डिताय दापयित्वा उभौ अपि आशिषा अनुगृहीतवान्।